ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणोऽपि भृविजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र 21तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे आदौ तावत् तत्र स्वम् आचष्टे इत्येतस्मिन् अर्थे स्वापि इति नामधातोः ण्यन्तस्य स्वापयति इत्यादीनि रूपाणि उक्तानि। तत्र तिलोपः इष्टपदभावान् न भवति प्रकृत्यैकाच् इति प्रकृतिभावकारणात्। अतः वृद्धिपुकौ इति तत्र उक्तं स्वापयति इति रूपाणि। ततः त्वां मां वा आचष्टे त्वापयति मापयति इत्येवम् उक्त्वा ततः परं तत्र उक्तं यत् मपर्यन्तस्य त्वमौ पररूपात् पूर्वं नित्यत्वात् टिलोपः पुक् वृद्धिः पुक् च। वृद्धिः पुक् ततः त्वादयति मादयति इति तु ग्रन्थकारस्य स्वकीयः पक्षः भवति। तत्र उक्तम् इति तु न्याय्यं, नाम इदमेव न्याय्यं भवति। कुतः अन्तरङ्गत्वात् पररूपे कृते प्रत्यैकादिति प्रकृतिभावात् इति। अन्तरङ्गत्वात् तत्र पररूपे सति प्रकृत्यैकाचिति प्रकृतिभावः भवति इति उक्तम्। अतः त्वादयति मादयति इति वक्तव्यमिति। न च प्रकृतिभावः भाष्ये प्रत्याख्यातिति भ्रमितव्यम् इत्युक्तं। भाष्यस्य प्रेष्ठाद्युदाहरणविशेषे अन्यथा सिद्धिपरत्वात् प्रेष्ठ इत्यादीनां तत्र प्रकारान्तरेण सिद्धिः कृता भवति। सोऽयं सर्वपक्षः अस्माभिः व्याख्यानं सविस्तरं पठितः। ततः त्वां मां वा आचष्टे त्वापयति मापयति इति वा अथवा तत्र त्वादयति मादयति इति वा, परन्तु तत्र नाम द्विवचने तु बहुवचने च भेदः भवति। युवाम् आवां वा युष्मयति अस्मयति, नाम तत्र मपर्यन्तस्य इति प्रत्ययोत्तरपदयोश्चेति न प्रवर्तते इत्युक्तम्। युष्मयति अस्मयति इत्येव भवति। ततः श्वानमाचष्टे शावयति इति तत्र रूपम् अस्माभिः पठितं। न स्तध्यते इति टिलोपः प्रकृतिभावस्तुना येन नाप्राप्तिन्यायेन टेः इत्यस्यैव बाधकः सः भत्वात् सम्प्रसारणम् इत्युक्तम्। ततः तत्रैव नाम तत्र शावि इति यद्रूपम् अस्माभिः नाम इति ण्यन्तः धातुः यः साधितः तस्य गते पाठे लटः लिटः लुटश्च उभयपदे अपि रूपाणि अस्माभिः उक्तानि। ततः तत्र गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। ताः पठित्वा अग्रे गच्छामः, अग्रिमपाठारम्भं कुर्मः। तत्र प्रकृतिभावस्तुनेति कुत इत्यत आह ये नेति टेः इति टिलोपे प्राप्ते सत्येव प्रकृत्यैकादित्यारभ्यते। न स्तध्यते इत्यस्य सृजिष्ठ इत्यादौ अप्राप्ताविप्रकृतिभाव आरभ्यते इति भावः भत्वादिति।
इष्टवत्वेन भत्वात् श्वयुर्मघो नाम तद्यते इति सम्प्रसारणमित्यर्थः। तथा च श्वन् इति स्थिते टिलोपे सति तस्य आभीयत्वेन असिद्धत्वात् अन्नन्तत्वात् वस्य सम्प्रसारणे पररूपे उकारस्य वृद्धौ आवादेशः। अतः शावी इति धातुः सिद्ध्यति इति भावः। अस्तु, धातुर् नाम एतावत्पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। एतावांश्च विशेषः आहत्य गते पाठे प्रवृत्तः। अयम् अस्मत्क्रमे अस्य नामधातुप्रकरणस्य एकविंशतितमः पाठः गतपाठः प्रवृत्तः। अधुना तावत् नामधातुप्रकरणस्य अस्य 22तमः पाठः आरब्धो भवति अस्माकं क्रमे। तत्र शावी क्षन्तव्यः, शावी इति यः नामधातुः अस्माभिः साधितः तस्य लृटि रूपाणि वदामः। तत्रापि परस्मैपदपक्षे आदौ शावयिष्यति, शावयिष्यतः, शावयिष्यन्ति, शावयिष्यसि, शावयिष्यत्थः, शावयिष्यथ, शावयिष्यामि, शावयिष्यावः, शावयिष्यामः। आत्मनेपदपक्षे शावयिष्यते, शावयिष्येते, शावयिष्यन्ते, शावयिष्यसे, शावयिष्येथे, शावयिष्यध्वे, शावयिष्ये, शावयिष्यावहे, शावयिष्यामहे। ततः लोटिपरस्मैपदपक्षे शावयतु, शावयतात्, शावयतां, शावयन्तु, शावय, शावयतात्, शावयतं, शावयत, शावयानि, शावयाव, शावयाम। आत्मनेपदपक्षे शावयतां, शावयेतां, शावयन्तां, शावयस्व, शावयेथां, शावयध्वं, शावयै, शावयावहै, शावयामहै। ततः लङि परस्मैपदपक्षे अशावयत्, अशावयताम्, अशावयन्, अशावयः, अशावयतम्, अशावयत, अशावयम्, अशावयाव, अशावयाम। आत्मनेपदपक्षे अशावयत, अशावयेताम्, अशावयन्त, अशावयथाः, अशावयेथाम्, अशावयध्वम्, अशावये, अशावयावहि, अशावयामहि। ततः विधिलिङि परस्मैपदपक्षे शावयेत, शावयेयातां, शावयेरन्, शावयेथाः, शावयेयाथां, शावयेध्वं, शावयेय, शावयेवहि, शावयेमहि। ततः आत्मनेपदपक्षे शावयेत, शावयेयातां, शावयेरन्, नैव परस्मैपदपक्षे आदौ वक्तव्यानि आसन् खलु, मया आत्मनेपदपक्षे उक्तानि अभूवन्। अस्तु, शावयेत्, शावयेतां, शावयेयुः, शावयेः, शावयेतं, शावयेत, शावयेयं, शावयेव, शावयेम। अस्तु, आत्मनेपदपक्षे तु उक्तानि एव। अस्तु, आशीलिङि परस्मैपदपक्षे शाव्यात्, शाव्यास्तां, शाव्यासुः, शाव्याः, शाव्यास्तं, शाव्यास्ता, शाव्यासं, शाव्यास्व, शाव्यास्म। आत्मनेपदपक्षे शावयिषीष्ठ, शावयिषीयास्तां, शावयिषीरन्, शावयिषीष्ठाः, शावयिषीयास्थां, शावयिषीध्वं, शावयिषीय, शावयिषीवहि, शावयिषीमहि। ततः नुङि परस्मैपदपक्षे अशशवत्, अशशवताम्, अशशवन्, अशशवः, अशशवतम्, अशशवत, अशशवम्, अशशाव, अशशाम, अशशाव, अशशाम। आत्मनेपदपक्षे अशशा एवं नैव, तत्र परस्मैपदपक्षे अशशावत्, अशशावताम्, अशशावन्, अशशावः, अशशावतम्, अशशावत, अशशावम्, अशशावाव, अशशाव। आत्मनेपदपक्षे अशशावत, अशशावेताम्, अशशावन्त, अशशावथाः, अशशावेथाम्, अशशावध्वम्, अशशावे, अशशावावहि, अशशावामहि। ततः लृङि परस्मैपदपक्षे अशावयिष्यत्, अशावयिष्यताम्, अशावयिष्यन्, अशावयिष्यः, अशावयिष्यतम्, अशावयिष्यत, अशावयिष्यम्, अशावयिष्याव, अशावयिष्याम। आत्मनेपदपक्षे अशावयिष्यत, अशावयिष्येताम्, अशावयिष्यन्त, अशावयिष्यथाः, अशावयिष्येथाम्, अशावयिष्यध्वम्, अशावयिष्ये, अशावयिष्यावहि, अशावयिष्यामहि इति इमानि रूपाणि भवन्ति। येन अत्र मतान्तरं पुरस्कृत्यापि उच्यमानं वर्तते। केषाञ्चन मते शुनयति इत्यपि रूपं भवति। तत् कथं भवति तद् उच्यते। अन्येत्विति मूले पश्यन्तु। अन्ये तु नस्तद्धिते इति न इह अतिरिष्यते क्व इष्टपदभावे सति।
एवं खलु कथयति इष्ठनि दृष्टस्य एव इष्ठवत् इत्यतिदेशः। इष्ठनि परतः एव यत् कार्यं दृष्टं तस्य एव अतिदेशः, नान्यस्य इति भावः। तद् इष्ठनि तस्य अदृष्टत्वात् इत्युक्तं मूले। अग्रे कथयति व्याख्या टेः इत्येव टिलोपः, टिलोपः इष्ठनि दृष्टः, न तु नस्तद्धिते इति। नाम टेः इत्यत्रैव इष्ठनपरकत्वमिति निमित्तत्वेन परिगण्यते। नस्तद्धिते इत्येतस्य कृते तत्र नाम इष्ठपरकत्वम् अपेक्षितमिति नास्ति खलु। कथयति अतः न अस्य अतिदेशः इत्यर्थः इति कृत्वा प्रकृते एतस्य अतिदेशो न भवति इत्युच्यते। कथयति ननु अतिशयेन ब्रह्म, अग्रे भिन्नः विचारः, नैव एतत् सम्बद्धः एव विचारः। अस्तु पठामः। ननु अतिशयेन ब्रह्म ब्रह्मिष्ठ इत्यत्र नस्तद्धिते इति टिलोपः दृष्टः, एवं खलु इत्यत आह ब्रह्मिष्ठ इत्यादाविति मूले पश्यन्तु। ब्रह्मिष्ठ इत्यादौ परत्वात् टेः इत्यस्यैव प्रवृत्तिः। कथयति तेनेति नस्तद्धिते इत्यस्य अप्रवर्तनेन इत्यर्थः। ततश्च प्रकृतिभावात् टेः इति लोपस्य अभावे सम्प्रसारणे शुनयति इति रूपम् इत्यर्थः। कथयति आहुः इति अस्वरसोद्भावनं, मूले उक्तं खलु आहुः इति। नाम एवं केचन कथयन्ति, तेषां मते अस्ति, मम तु तत्र स्वारस्यं नास्ति इति ग्रन्थकारः कथयति तद्बीजं तु ब्रह्मवच्छब्दादिष्ठनि टेरिति टिलोपापवादे विन्मतोर्लुकिति मतुपः लुकि नस्तद्धिते इति टिलोपः दृष्टः एव। ततश्च इष्ठनि तस्य अदृष्टत्वादिति अयुक्तम् इति कथयति। किञ्च ब्रह्मिष्ठ इत्यादौ परत्वात् टेः इत्यस्य प्रवृत्तिः इत्ययुक्तम् इति अयुक्तम्। केवलस्य ब्रह्मन् शब्दस्य वेदादिवचनस्य गुणवचनत्वाभावेन इष्ठनो दुर्लभत्वात् अजादिगुणवचनादेव इत्युक्तेः। मत्वन्ताद् इष्ठनि तु मतोर्लुकि तेन टेः इत्यस्य प्रवृत्तिबोधन लुगुत्तरम् तद् अप्रवृत्त्या परत्वात् इत्यपि असङ्गतिः इति शब्देन्दुशेखरे स्थितं। नाम शब्देन्दु उद्ग्रन्थस्थः अत्र विचारः क्रियमाणः अस्ति। शब्देन्दुशेखरे एवं रीत्या तत्र स्थितं वर्तते इति। नाम दीक्षितस्य अस्वारस्यस्य समर्थनमिव तत्र दृश्यते। अतः दीक्षितेन यदुक्तं नाम इति आहुः नाम शुनयति इति तु अन्येषां मते रूपं भवति। शुनयति इति चेत् नाम तद् श्वन् इत्यत्र सम्प्रसारणं भवति, परन्तु नकारलोपः न भवति इति भावः। सम्प्रसारणे सति तर्हि शुन इणिचि सति शुनि इति धातुः अत्र जायते इति भावः। समीचीनं। शुनि धातुः जायते यदि अन्येषां मते, तर्हि एतत् पक्षे अपि रूपाणि कथयामः। तत्र लटि आम् शुनयति शुनयतः शुनयन्ति शुनयसि शुनयत्थः शुनयथः शुनयामि शुनयावः शुनयामः, एवं खलु। आत्मनेपदपक्षे शुनयते शुनयेते शुनयन्ते शुनयसे शुनयेथे शुनयध्वे शुनये शुनयावहे शुनयामहे। लिटि परस्मैपदपक्षे शुनयाञ्चकार शुनयाञ्चक्रतुः शुनयाञ्चक्रुः शुनयाञ्चकर्थ शुनयाञ्चक्रतुः शुनयाञ्चक्र शुनयाञ्चकार शुनयाञ्चक्र शुनयाञ्चक्रिव शुनयाञ्चक्रिम भूरिटि शुनयां बभूव शुनयां बभूवतुः शुनयां बभूवुः शुनयां बभूविथ शुनयां बभूवथुः शुनयां बभूव शुनयां बभूव शुनयां बभूविव शुनयां बभूविम असिरिटि शुनयामास शुनयामासतुः शुनयामासुः शुनयामासिथ शुनयामासथुः शुनयामास शुनयामास शुनयामासिव शुनयामासिम। आत्मनेपदपक्षे शुनयाञ्चक्रे शुनयाञ्चक्राते शुनयाञ्चक्रिरे शुनयाञ्चक्रिषे शुनयाञ्चक्राथे शुनयाञ्चक्रिड्ढे शुनयाञ्चक्रे शुनयाञ्चक्रिवहे शुनयाञ्चक्रिमहे।
ततः लुटि। शुनयिता शुनयितारौ शुनयितारः शुनयितासि शुनयितास्थः शुनयितास्थ शुनयितास्मि शुनयितास्वः शुनयितास्मः। आत्मनेपदपक्षे शुनयिता शुनयितारौ शुनयितारः शुनयितासे शुनयितासाथे शुनयिताध्वे शुनयिताहे शुनयितास्वहे शुनयितास्महे। एवं खलु। ततः लृटि परस्मैपदपक्षे शुनयिष्यति शुनयिष्यतः शुनयिष्यन्ति शुनयिष्यसि शुनयिष्यत्थः शुनयिष्यथ शुनयिष्यामि शुनयिष्यावः शुनयिष्यामः। आत्मनेपदपक्षे शुनयिष्यते शुनयिष्येते शुनयिष्यन्ते शुनयिष्यसे शुनयिष्येथे शुनयिष्यध्वे शुनयिष्ये शुनयिष्यावहे शुनयिष्यामः। ततः लोटि परस्मैपदपक्षे शुनयतु शुनयतात् शुनयतां शुनयन्तु शुनय शुनयतात् शुनयतं शुनयत शुनयानि शुनयाव शुनयाम। लङि क्षन्तव्य लोटि आत्मनेपदपक्षे शुनयतां शुनयेतां शुनयन्तां शुनयस्व शुनयेथां नैव सत्यं सत्यं शुनयस्व शुनयेथां शुनयध्वं शुनयै शुनयावहै शुनयामहै। एवं खलु इति लोटीमानि रूपाणि। लङि परस्मैपदपक्षे अशुनयत् अशुनयताम् अशुनयन् अशुनयः अशुनयतम् अशुनयत अशुनयम् अशुनयाव अशुनयाम। आत्मनेपदपक्षे अशुनयता अशुनयेताम् अशुनयन्त अशुनयथाः अशुनयेथाम् अशुनयध्वम् अशुनये अशुनयावहि अशुनयामहि। ततः विधिलिङि परस्मैपदपक्षे शुनयेत् शुनयेतां शुनयेयुः शुनयेः शुनयेतं शुनयेत शुनयेयं शुनयेव शुनयेम। आत्मनेपदपक्षे शुनयेता शुनयेयातां शुनयेरन् शुनयेथाः शुनयेयाथां शुनयेध्वं शुनयेय शुनयेवहि शुनयेमहि। ततः आशीर्लिङि परस्मैपदपक्षे शून्यात् शून्यास्तां शून्यासुः शून्याः शून्यास्तं शून्यास्त शून्यासं शून्यास्व शून्यास्म। आत्मनेपदपक्षे शुनयिषीष्ट शुनयिषीयास्तां शुनयिषीरन् शुनयिषीष्ठाः शुनयिषीयास्थां शुनयिषीढ्वं शुनयिषीय शुनयिषीवहि शुनयिषीमहि। ततः लुङि परस्मैपदपक्षे अशुशुनत् अशुशुनताम् अशुशुनन् अशुशुनः अशुशुनतम् अशुशुनत अशुशुनम् अशुशुनाव अशुशुनाम। आत्मनेपदपक्षे अशुशुनता अशुशुनत अशुशुनेताम् अशुशुनन्त अशुशुनथाः अशुशुनेथाम् अशुशुनध्वम् अशुशुने अशुशुनावहि अशुशुनामहि। ततः लृङि परस्मैपदपक्षे अशुनयिष्यत् अशुनयिष्यताम् अशुनयिष्यन् अशुनयिष्यः अशुनयिष्यतम् अशुनयिष्यत अशुनयिष्यम् अशुनयिष्याव अशुनयिष्याम। आत्मनेपदपक्षे अशुनयिष्यता अशुनयिष्येताम् अशुनयिष्यन्त अशुनयिष्यथाः अशुनयिष्येथाम् अशुनयिष्यध्वम् अशुनयिष्ये अशुनयिष्यावहि अशुनयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे कथयति व्याख्याता विद्वयति इति मूले अस्ति खलु विद्वांसम् आचष्टे विद्वयति कथय विद्वस् शब्दात् अणौ टिलोपः। एवं खलु विद्वस् इ टिलोपे सति विद्व इ विद्वि इति जायते खलु। अतः तत्र विद्वि इति नामधातोः रूपाणि अत्र आदौ वदामः। ततः अत्र मतान्तराणि सन्ति तानि मतान्तराणि अपि आलोचयिष्यामः चर्चयिष्यामः तेषां विषये। तत्र लटि परस्मैपदपक्षे विद्वयति विद्वयति विद्वयतः विद्वयन्ति विद्वयसि विद्वयत्थः विद्वयथ विद्वयामि विद्वयावः विद्वयामः। आत्मनेपदपक्षे विद्वयते विद्वयेते विद्वयन्ते विद्वयसे विद्वयेथे विद्वयध्वे विद्वये विद्वयावहे विद्वयामहे। ततः लिटि परस्मैपदपक्षे विद्वयाञ्चकार विद्वयाञ्चक्रतुः विद्वयाञ्चक्रुः विद्वयाञ्चकर्थ विद्वयाञ्चक्रतुः विद्वयाञ्चक्र विद्वयाञ्चकार विद्वयाञ्चक्रुव विद्वयाञ्चक्रुम। असि लिटि
विद्वयामास विद्वयामासतुः विद्वयामासुः विद्वयामासिथ विद्वयामासथुः विद्वयामासा विद्वयामास विद्वयामासिव विद्वयामासिम। ततः आत्मनेपदपक्षे विद्वयान् चक्रे विद्वयान् चक्राते विद्वयान् चक्रिरे विद्वयान् चक्रिषे विद्वयान् चक्राते विद्वयान् चक्रिड्भे विद्वयान् चक्रे विद्वयान् चक्रिवहे विद्वयान् चक्रिमहे। ततः भुविलिटि विद्वयां बभूव विद्वयां बभूवतुः विद्वयां बभूवुः विद्वयां बभूविथ विद्वयां नैव एतत्तु सम्पन्नम्। अधुना लुटि परस्मैपदपक्षे विद्वयिता विद्वयितारो विद्वयितारः विद्वयितासि विद्वयितास्थः विद्वयितास्थ विद्वयितास्मि विद्वयितास्वः विद्वयितास्मः। आत्मनेपदपक्षे विद्वयिता विद्वयितारो विद्वयितारः विद्वयितासे विद्वयितासाथे विद्वयिताद्वे विद्वयिताहे विद्वयितास्वहे विद्वयितास्महे। तथा लृटि परस्मैपदपक्षे विद्वयिष्यति विद्वयिष्यतः विद्वयिष्यन्ति विद्वयिष्यसि विद्वयिष्यत्थः विद्वयिष्यथ विद्वयिष्यामि विद्वयिष्यावः विद्वयिष्यामः। आत्मनेपदपक्षे विद्वयिष्यते विद्वयिष्येते विद्वयिष्यन्ते विद्वयिष्यसे विद्वयिष्येथे विद्वयिष्यद्वे विद्वयिष्ये विद्वयिष्यावहे विद्वयिष्यामहे। ततः लोटि परस्मैपदपक्षे विद्वयतु विद्वयतात् विद्वयतां विद्वयन्तु विद्वय विद्वयतात् विद्वयतं विद्वयत विद्वयानि विद्वयाव विद्वयाम। आत्मनेपदपक्षे विद्वयतां विद्वयेतां विद्वयन्तां विद्वयस्व विद्वयेथां विद्वयध्वं विद्वयै विद्वयावहै विद्वयामहि। ततः लङि परस्मैपदपक्षे अविद्वयत् अविद्वयताम् अविद्वयन् अविद्वयः अविद्वयतम् अविद्वयता अविद्वयम् अविद्वयाव अविद्वयाम। आत्मनेपदपक्षे अविद्वयता अविद्वयेताम् अविद्वयन्त अविद्वयथाः अविद्वयेथाम् अविद्वयध्वम् अविद्वये अविद्वयावहि अविद्वयामहि। ततः विधिलिङ्गि परस्मैपदपक्षे विद्वयेत् विद्वयेतां विद्वयेयुः विद्वयेः विद्वयेतं विद्वयेता विद्वयेयं विद्वयेव विद्वयेम। आत्मनेपदपक्षे विद्वयेता विद्वयेयातां विद्वयेरं विद्वयेथाः विद्वयेयाथां विद्वयेध्वं विद्वयेय विद्वयेवहि विद्वयेमहि। ततः आशीर्लिङ्गि परस्मैपदपक्षे विद्यात् विद्यास्तां विद्यासुः विद्याः विद्यास्तं विद्यास्त विद्यासं विद्यास्व विद्वयास्म। आत्मनेपदपक्षे विद्वयिषीष्ट विद्वयिषीयास्तां विद्वयिषीरन् विद्वयिषीष्ठाः विद्वयिषीयास्थां विद्वयिषीढ्वं विद्वयिषीय विद्वयिषीवहि विद्वयिषीमहि। ततः लुङि परस्मैपदपक्षे अविविद्वत् अविविद्वताम् अविविद्वन् अविविद्वः अविविद्वतम् अविविद्वत अविविद्वम् अविविद्वाव अविविद्वाम। आत्मनेपदपक्षे अविविद्वता अविविद्वयताम् अविविद्वन्ता अविविद्वथाः अविविद्वयथाम् अविविद्वध्वम् अविविद्वे अविविद्वावहि अविविद्वामहि। तथा लृङि परस्मैपदपक्षे अविद्वयिष्यत् अविद्वयिष्यताम् अविद्वयिष्यन् अविद्वयिष्यः अविद्वयिष्यतम् अविद्वयिष्यत अविद्वयिष्यम् अविद्वयिष्याव अविद्वयिष्याम। आत्मनेपदपक्षे अविद्वयिष्यता अविद्वयिष्येताम् अविद्वयिष्यन्ता अविद्वयिष्यथाः अविद्वयिष्येथाम् अविद्वयिष्यध्वम् अविद्वयिष्ये अविद्वयिष्यावहि अविद्वयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अधुना अग्रे उच्यते ननु इष्टवत्वात् भत्वे णौ परतः णिचः इष्टवत्वं भवति खलु ततः भत्वं भवति खलु। वसोः सम्प्रसारणम् इत्याशङ्क्य आह अङ्गवृत्तेति मूले परिभाषया सम्प्रसारणं न इत्येके खलु विद्वस् इत्यत्र वकारस्य सम्प्रसारणं न भवति इति केचन कथयन्ति। अङ्गवृत्तपरिभाषा नाम अङ्गवृत्ते पुनर्वृत्तौ अविधिः अथवा अङ्गवृत्ते पुनर्नाङ्गविधिः। एकस्मिन् अङ्गकार्ये जाते पुनः अपरम् अङ्गकार्यं न भवति इति भावः। तर्हि प्रकृते टिलोपरूपे अङ्गकार्ये जाते अथवा टिलोपरूप अङ्गकार्यानन्तरं
सम्प्रसारणरूपम् अङ्गकार्यं न भवेत् इति केचन आचार्याः कथयन्ति। तदेव व्याख्यातः अङ्गवृत्ते पुनर्वृत्तावविधिः पुनर्वृत्तौ अविधिः इति परिभाषेत्यर्थः। अङ्गकार्ये कृते पुनर्नाङ्गकार्यमिति तदर्थः वस्तुतस्तु इति केचन कथयन्ति, नाम सम्प्रसारणं न भवति इति। वस्तुतस्तु कथ्यते विद्वयतीत्यत्र टेः एवं खलु इति असो लोपे, नाम विद्वस् इ इत्यवस्थायाम् अस् इत्येतस्य लोपे वस्वन्तत्वाभावात्, नाम वस्वन्तत्वं न भवति। सम्प्रसारण अप्रसक्तेः अङ्गवृत्तपरिभाषोपन्यासः वृथा इति अस्वरसं सूचयति इत्येके, नाम इति केचन कथयन्ति इति भावः। सम्प्रसारणे इति मूले सम्प्रसारणे वृद्धौ आवादेशे च सम्प्रसारणे एवं विद्वस् इत्यत्र कथयति वृद्धौ आवादेशे च विदावयतीत्यन्ये, नाम विद्वस् इ इत्यवस्थायां टिलोपात् परं टिलोपः भवति, तदनन्तरं किम् अवशिष्यते, विद्वु इति अवशिष्यते खलु, सम्प्रसारणम् एवं खलु। ततः नाम वसोः सम्प्रसारणं ततः किमायातं विदु इ, ततः अकन्यणितित्यनेन वृद्धिः, विदौ इ, ततः आवादेशे विदाव इ विदावि इति केचन कथयन्ति इति भावः। तदेव व्याख्यातः विद्युच्छब्दार्णौ इष्टवत्वेन टिलोपे कृते वकारस्य सम्प्रसारणे पूर्वरूपे उकारस्य वृद्धौ आवादेशे विदावयतीत्यन्ये मन्यन्ते इत्यर्थः इति। अन्येषाम् अत्रापि अस्वरसः एव ग्रन्थकर्तुः, परन्तु आदौ रूपाणि वदामः। तत्र लटि परस्मैपदपक्षे विदावयति विदावयतः, नाम एतत् अन्येषां मते विदावयति विदावयतः विदावयन्ति विदावयसि विदावयत्थः विदावयथ विदावयामि विदावयावः विदावयामः आत्मनेपदपक्षे विदावयते विदावयेते विदावयन्ते विदावयसे विदावयेथे विदावयद्भे विदावये विदावयावहे विदावयामहे। ततः लिटि परस्मैपदपक्षे विदावयाञ्चकार विदावयाञ्चक्रुतुः विदावयाञ्चक्रुः विदावयाञ्चक्रथ विदावयाञ्चक्रुतुः विदावयाञ्चक्र विदावयाञ्चकार विदावयाञ्चकर विदावयाञ्चकृभ विदावयाञ्चकृम भूलिटि विदावयां बभूव विदावयां बभूवतुः विदावयां बभूवुः विदावयां बभूविथ विदावयां बभूवथुः विदावयां बभूव विदावयां बभूव विदावयां बभूविव विदावयां बभूविम असिरिटि विदावयामास विदावयामासतुः विदावयामासुः विदावयामासिथ विदावयामासथुः विदावयामास विदावयामास विदावयामासिव विदावयामासिम आत्मनेपदपक्षे विदावयाञ्चक्रे विदावयाञ्चक्राते विदावयाञ्चक्रिरे विदावयाञ्चकृषे विदावयाञ्चक्राथे विदावयाञ्चकृड्भे विदावयाञ्चक्रे विदावयाञ्चकृवहे विदावयाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे विदावयिता विदावयितारौ विदावयितारः विदावयितासि विदावयितास्थः विदावयितास्थ विदावयितास्मै विदावयितास्वः विदावयितास्मः आत्मनेपदपक्षे विदावयिता विदावयितारौ विदावयितारः विदावयितासे विदावयितासाथे विदावयिताद्भे विदावयिताहे विदावयितास्वहे विदावयितास्मै। तथा लृटि परस्मैपदपक्षे विदावयिष्यति विदावयिष्यतः विदावयिष्यन्ति विदावयिष्यसि विदावयिष्यत्थः विदावयिष्यथ विदावयिष्यामि विदावयिष्यावः विदावयिष्यामः आत्मनेपदपक्षे विदावयिष्यते विदावयिष्येते विदावयिष्यन्ते विदावयिष्यसे विदावयिष्येथे विदावयिष्यद्भे विदावयिष्ये विदावयिष्यावहे विदावयिष्यामहे। ततः लोटि परस्मैपदपक्षे विदावयतु विदावयतात् विदावयतां विदावयन्तु विदावय विदावयतात् विदावयतं विदावयत विदावयानि विदावयाव विदावयाम आत्मनेपदपक्षे विदावयतां विदावयेतां विदावयन्तां विदावयस्व विदावयेथां विदावयध्वं विदावयै विदावयावहै विदावयामहे। ततः लङि परस्मैपदपक्षे अविदावयत् अविदावयताम् अविदावयन् अविदावयः अविदावयतम् अविदावयत अविदावयम् अविदावयाव अविदावयाम आत्मनेपदपक्षे अविदावयता अविदावयेताम् अविदावयन्त अविदावयथाः अविदावयेथाम् अविदावयध्वम् अविदावये अविदावयावहि अविदावयामहि। विधिलिङ्गि परस्मैपदपक्षे
विदावयेत् विदावयेतां विदावयेयुः विदावयेः विदावयेतं विदावयेत विदावयेयं विदावयेव विदावयेम आत्मनेपदपक्षे विदावयेत विदावयेयातां विदावयेरन् विदावयेथाः विदावयेयाथां विदावयेध्वं विदावयेय विदावयेवहि विदावयेमहि। ततः आशिनीप्रश्नपक्षे विदाव्यात् विदाव्यास्तां विदाव्यासुः विदाव्याः विदाव्यास्तं विदाव्यास्त विदाव्यासं विदाव्यास्व विदाव्यास्मात्मनेपदपक्षे विदावयिषीष्ट विदावयिषीयास्तां विदावयिषीरन् विदावयिषीष्ठाः विदावयिषीयास्तां विदावयिषीढ्वं विदावयिषीय विदावयिषीवहि विदावयिषीमहि। ततः लुङि परस्मैपदपक्षे अविविदावत् अविविदावताम् अविविदावन् अविविदावः अविविदावतम् अविविदावत अविविदावम् अविविदावाव अविविदावाम आत्मनेपदपक्षे अविविदावत अविविदावेताम् अविविदावन्त अविविदावथाः अविविदावेथाम् अविविदावध्वम् अविविदावे अविविदावावहि अविविदामामहि। ततः लृङि परस्मैपदपक्षे अविदावयिष्यत् अविदावयिष्यताम् अविदावयिष्यन् अविदावयिष्यः अविदावयिष्यतम् अविदावयिष्यत अविदावयिष्यम् अविदावयिष्याव अविदावयिष्याम आत्मनेपदपक्षे अविदावयिष्यत अविदावयिष्येताम् अविदावयिष्यन्त अविदावयिष्यथाः अविदावयिष्येथाम् अविदावयिष्यध्वम् अविदावयिष्ये अविदावयिष्यावहि अविदावयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे कथयति अत्रापि पूर्ववदेव अस्वरसः नाम एवं रीत्या विदावि इति अणिन्तस्य विद्वांसमाचष्टे इत्येतस्मिन् अर्थे पूर्वत अस्वरसः अस्ति ग्रन्थकर्तुः। कथयति टिलोपे सति वस्वन्तत्वाभावात् नाम टिलोपः यदा कृतः तदा वस्वन्तत्वमेव न भवति। अतः वसो सम्प्रसारणमित्यनेन सम्प्रसारणं कथं कथयति नित्यत्वादिति मूले पश्यन्तु नित्यत्वात् टिलोपात् प्राक् सम्प्रसारणम् इति कथयति टिलोपे कृते अकृते च प्रवृत्तेः सम्प्रसारणं नित्यम् एवं खलु किं कथयति नित्यत्वात् टिलोपात् प्राक् सम्प्रसारणं नित्यत्वात् टिलोपात् पूर्वं सम्प्रसारणं भवति। टिलोपे कृते अकृते च प्रवृत्तेः नाम टिलोपे कृते सम्प्रसारणं कुतः यतोहि प्राक्तनपङ्क्तौ उक्तं खलु किं टिलोपे सति वस्वन्तत्वाभावात् कथयति टिलोपस्तु कृते सम्प्रसारणे पूर्वरूपे च कृते टिलोपस्तु कृते सम्प्रसारणे पूर्वरूपे च कृते उसो भवति उस् इति यद् अवशिष्यते तस्य भवति एवमेवं सत्यं सत्यं कृते तु असः इत्यनित्यः एवं खलु नाम एतेन पुनः आदौ तु उक्तं किमुक्तं पश्यन्तु टिलोपे सति वस्वन्तत्वाभावात् नाम अस्वरसः इति प्रयुक्तः खलु। तर्हि अग्रे पुनः कथयति नित्यत्वात् टिलोपात् प्राक् सम्प्रसारणं। तर्हि तत्र कथं युक्तिं दर्शयति नाम तदेव टिलोपे कृते अकृते च प्रवृत्तेः इदानीं पूर्वं कृतं यदि टिलोपे कृते सति वस्वन्तत्वं न भवति तर्हि अधुना टिलोपे कृते सति पुनः सम्प्रसारणस्य प्रवृत्तिः कथं प्रदर्श्यते एवं खलु इति प्रश्नः भवति। अतः सम्प्रसारणं वसो सम्प्रसारणम् इत्यनेनैव खलु अन्येन केनचित् तर्हि सः विषयः भिन्नः परन्तु तस्य उल्लेखः कर्तव्यः आसीत्। अतः अस्वारस्ये कारणम् इति यद् व्याख्यात्र उच्यमानम् अस्ति तत्र चिन्तनीयम् इतोपि अस्तु कथयति अग्रे किम् उक्तं टिलोपस्तु कृते सम्प्रसारणे पूर्वरूपे च कृते उसः भवति अकृते तु असः इति अनित्यः एतत्तु अवगम्यते अस्तु इति कृत्वा टिलोपः नित्यः भवति इति टिलोपः नाम सम्प्रसारणमेव नित्यं भवति इति तत्र कारणमस्ति कथयति शब्दान्तरस्य प्राप्नुवन् विधिः अनित्यः इति न्यायादिति भावः। अकृते
तु सम्प्रसारणे असः प्राप्नोति टिलोपः। अतः शब्दान्तरस्य अत्र टिलोपविधिः प्राप्नुवन् अनित्यः भवति इति परिभाषा अस्ति। ओहो, एतेन कारणेन तस्य अनित्यता सम्प्रसारणापेक्षया उच्यते इति भावः। तर्हि एषा परिभाषा अत्र निवेशनीया, ततः व्याख्यानम् अवगन्तव्यम्। अस्तु, अग्रे गते। ननु कृतेऽपि सम्प्रसारणे पररूपात् प्राक् एवं खलु विद्वस् णिच् इत्यवस्थायां सम्प्रसारणं विद् उ अस् इ तत्र सम्प्रसारणाच्चेति पररूपं भवति खलु, तत्र उच्यते पररूपात् प्राग् असः एव टिलोपः इति तस्य नित्यत्वम् इत्यतः आह। किमाह अन्तरङ्गत्वात् पूर्वं टिलोपः इति मूलमुक्तम्। अन्तरङ्गत्वात् पूर्वं टिलोपः सम्प्रसारणे पूर्वरूपे च कृते खलु विदुस् इति जायते खलु। उसो लोपेऽपि वस्वन्तत्वस्य विनङ्क्ष्यत्वात् न सम्प्रसारणम् इति अस्वरसं सूचयति इत्यपरे, न विदयतीत्यपरे कथयति। एवं विद्वयतीति प्रथमपक्ष एव स्थितः, तत्राङ्गवृत्तपरिभाषोपन्यास एव वृथा इति स्थितम् इति कथयति। पूर्वं यद्रूपम् उक्तं तदेव अत्र वरम् इति प्रथमपक्षे यद्रूपम् अत्र प्रतिपाद्यते। तथापि येषां मते तत्र विधि इति धातुः भवति तेषां पक्षेपि रूपाणि वदामः। तत्र लटि परस्मैपदपक्षे विदयति विदयतः विदयन्ति विदयसि विदयत्थः विदयथ विदयामि विदयावः विदयामः आत्मनेपदपक्षे विदयते विदयेते विदयन्ते विदयसे विदयेथे विदयध्वे विदये विदयावहे विदयामहे। ततः लिटि परस्मैपदपक्षे विदयाञ्चकार विदयाञ्चक्रतुः विदयाञ्चक्रुः विदयाञ्चकर्थ विदयाञ्चक्रतुः विदयाञ्चक्र विदयाञ्चकार विदयाञ्चकर विदयाञ्चक्रिव विदयाञ्चक्रिम। भुवि लिटि विदयां बभूव विदयां बभूवतुः विदयां बभूवुः विदयां बभूविथ विदयां बभूवथुः विदयां बभूव विदयां बभूव विदयां बभूविव विदयां बभूविम। असिलिटि विदयामास विदयामासतुः विदयामासुः विदयामासिथ विदयामासथुः विदयामास विदयामास विदयामासिव विदयामासिम। आत्मनेपदपक्षे विदयाञ्चक्रे विदयाञ्चक्राते विदयाञ्चक्रिरे विदयाञ्चक्रिषे विदयाञ्चक्राथे विदयाञ्चक्रिड्वे विदयाञ्चक्रे विदयाञ्चक्रिवहे विदयाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे विदयिता विदयितारौ विदयितारः विदयितासि विदयितास्थः विदयितास्थ विदयितास्मि विदयितास्वः विदयितास्मः। आत्मनेपदपक्षे विदयिता विदयितारौ विदयितारः विदयितासे विदयितासाथे विदयिताध्वे विदयितासे विदयितास्वहे विदयितास्महे विदयितासे विदयितासाथे विदयिताध्वे विदयिताहे विदयितास्वहे विदयितास्महे। ततः लृटि परस्मैपदपक्षे विदयिष्यति विदयिष्यतः विदयिष्यन्ति विदयिष्यसि विदयिष्यत्थः विदयिष्यथ विदयिष्यामि विदयिष्यावः विदयिष्यामः। आत्मनेपदपक्षे विदयिष्यते विदयिष्येते विदयिष्यन्ते विदयिष्यसे विदयिष्येथे विदयिष्यध्वे विदयिष्ये विदयिष्यावहे विदयिष्यामहे। लोटि परस्मैपदपक्षे विदयतु विदयतात् विदयतां विदयन्तु विदय विदयतात् विदयतं विदयत विदयानि विदयाव विदयाम। आत्मनेपदपक्षे विदयतां विदयेतां विदयन्तां विदयस्व विदयेथां विदयध्वं विदयै विदयावहै विदयामहै। ततः लङि परस्मैपदपक्षे अविदयत् अविदयताम् अविदयन् अविदयः अविदयतम् अविदयत अविदयम् अविदयाव अविदयाम। आत्मनेपदपक्षे अविदयता अविदयेताम् अविदयन्त अविदयथाः अविदयेथाम् अविदयध्वम् अविदये अविदयावहि अविदयामहि। ततः विधिलिङि परस्मैपदपक्षे विदयेद् विदयेतां विदयेयुः विदयेः विदयेतं विदयेत विदयेयं विदयेव विदयेम। आत्मनेपदपक्षे विदयेत विदयेयातां विदयेरन् विदयेथाः विदयेयाथां विदयेध्वं विदयेय विदयेवहि विदयेमहि। ततः आशीलिङि परस्मैपदपक्षे विद्यात् विद्यास्तां विद्यासुः विद्याः विद्यास्तं विद्यास्त विद्यासं विद्यास्व विद्यास्म। आत्मनेपदपक्षे विदयिषेष्ठ विदयिषीयास्तां विदयिषीरन् विदयिषेष्ठाः विदयिषीयास्थां विदयिषीढ्वं विदयिषीय विदयिषीवहि विदयिषीमहि। ततः लुङि परस्मैपदपक्षे
अविविदत् अविविदताम् अविविदन् अविविदः अविविदतम् अविविदत अविविदम् अविविदाव अविविदाम आत्मनेपदपक्षे अविविदता अविविदेयताम् अविविदन्त अविविदथाः अविविदेयथाम् अविविदध्वम् अविविदे अविविदावहि अविविदामहि ततः लृङि परस्मैपदपक्षे अविदयिष्यत् अविदयिष्येताम् अविदयिष्यन् अविदयिष्यः पुनः वदामि अविदयिष्यत् अविदयिष्यताम् अविदयिष्यन् अविदयिष्यः अविदयिष्यतम् अविदयिष्यत अविदयिष्यम् अविदयिष्याव अविदयिष्याम आत्मनेपदपक्षे अविदयिष्यत अविदयिष्येताम् अविदयिष्यन्त अविदयिष्यथाः अविदयिष्येथाम् अविदयिष्यध्वम् अविदयिष्ये अविदयिष्यावहि अविदयिष्यामहि इति इमानि रूपाणि तत्र भवन्ति इति विद्वान् समाचष्टे विद्वयति इत्येतस्मिन् अर्थे अत्र कश्चन विशिष्टः विचारः प्रवृत्तः। ततः अग्रे इदानीम् उदञ्चमाचष्टे उदीचयति इत्यस्य खलु मूले तद्विषये उच्यमानं वर्तते। तत्र व्याख्याता कथयति उत्पूर्वकात् अञ्चेः ऋत्विगित्यादिना ऋत्विगदृगसृग्दिगृह्णिदञ्जुयुजुगृञ्चाञ्च एवं खलु क्विनि उद अञ्च क्विन् अनितामिति न लोपे उदच्च शब्दः पूर्वं पठितः अस्ति अस्माभिः तस्मान्नौ इष्टवत्वेन नाम उदञ्चम् आचष्टे इति भावः एवं खलु कथयति तस्मान्नौ इष्टवत्वेन भत्वात् का स्थितिः जाता उदच् इ कथयति भत्वात् अचः इत्यकारलोपं बाधित्वा अचः इति सूत्रं पूर्वं पठितं खलु इदम् अकारलोपं बाधित्वा उद ईत् इति ईत्वे उदीचि इति णन्ताल् लडादयः इति भावः एवं खलु। अतः अत्र रूपाणि वदामः लुङि कश्चन विशेषः उच्यमानः विशेषः वक्ष्यते तत् पश्चात् द्रक्ष्यामः आदौ रूपाणि वदामः आशीलिङ्गं यावत् तत्र उदीचि इति भवति खलु अस्य लटि परस्मैपदपक्षे उदीचयति उदीचयतः उदीचयन्ति उदीचयसि उदीचयत्थः उदीचयथ उदीचयामि उदीचयावः उदीचयामः आत्मनेपदपक्षे उदीचयते उदीचयेते उदीचयन्ते उदीचयसे उदीचयेथे उदीचयद्वे उदीचये उदीचयावहे उदीचयामहे ततः लिटि परस्मैपदपक्षे उदीचयाञ्चकार उदीचयाञ्चकृतुः उदीचयाञ्चक्रुः उदीचयाञ्चकर्थ उदीचयाञ्चकृतुः उदीचयाञ्चक्र उदीचयाञ्चकार उदीचयाञ्चकर उदीचयाञ्चकृप उदीचयाञ्चकृम भुविलिटि उदीचयां बभूव उदीचयां बभूवतुः उदीचयां बभूवुः उदीचयां बभूविथ उदीचयां बभूवथुः उदीचयां बभूव उदीचयां बभूव उदीचयां बभूविव उदीचयां बभूविम असिलिटि उदीचयामास उदीचयामासतुः उदीचयामासुः उदीचयामासिथ उदीचयामासथुः उदीचयामास उदीचयामास उदीचयामासिव उदीचयामासिम ततः आत्मनेपदपक्षे उदीचयाञ्चक्रे उदीचयाञ्चक्राते उदीचयाञ्चक्रिरे उदीचयाञ्चकृषे उदीचयाञ्चक्राथे उदीचयाञ्चकृड्वे उदीचयाञ्चक्रे उदीचयाञ्चकृवहे उदीचयाञ्चकृमहे ततः लुटि परस्मैपदपक्षे उदीचयिता उदीचयितारौ उदीचयितारः उदीचयितासि उदीचयितास्थः उदीचयितास्थ उदीचयितास्मि उदीचयितास्वः उदीचयितास्मः आत्मनेपदपक्षे उदीचयिता उदीचयितारौ उदीचयितारः उदीचयितासे उदीचयितासाथे उदीचयिताद्वे उदीचयिताहे उदीचयितास्वहे उदीचयितास्महे ततः लृटि परस्मैपदपक्षे उदीचयिष्यति उदीचयिष्यतः उदीचयिष्यन्ति उदीचयिष्यसि उदीचयिष्यथः उदीचयिष्यथ उदीचयिष्यामि उदीचयिष्यावः उदीचयिष्यामः आत्मनेपदपक्षे उदीचयिष्यते उदीचयिष्यते उदीचयिष्यन्ते उदीचयिष्यसे उदीचयिष्येथे उदीचयिष्यद्वे उदीचयिष्ये उदीचयिष्यावहे उदीचयिष्यामः ततः लोटि परस्मैपदपक्षे उदीचयतु उदीचयतात् उदीचयताम् उदीचयन्तु उदीचय उदीचयतात् उदीचयतम् उदीचयत उदीचयम् उदीचयानि उदीचयाव उदीचयाम आत्मनेपदपक्षे
उदीचयताम् उदीचयेताम् उदीचयन्ताम् उदीचयस्व उदीचयेताम् उदीचयध्वम् उदीचयै उदीचयावहै उदीचयामहि। ततः अग्रे लुङ्लकारे तत्र नैव लङ्लकारः भवति खलु अग्रे एवम् आड्जादिनम् आटश्च इति स्मर्तव्यम्। औदीचयत् औदीचयत् औदीचयताम् औदीचयन् औदीचयः औदीचयतम् औदीचयत औदीचयम् औदीचयाव औदीचयाम आत्मनेपदपक्षे औदीचयत औदीचयेताम् औदीचयन्त औदीचयथाः औदीचयेथाम् औदीचयध्वम् औदीचये औदीचयावहि औदीचयामहि। ततः विधिनिः परस्मैपदपक्षे उदीचयेत् उदीचयेताम् उदीचयेरन् उदीचयेः उदीचयेतम् उदीचयेत उदीचयेयम् उदीचयेव उदीचयेम आत्मनेपदपक्षे उदीचयेत उदीचयेयाताम् उदीचयेरन् उदीचयेथाः उदीचयेयाथाम् उदीचयेध्वम् उदीचयेय उदीचयेव उदीचयेम आत्मनेपदपक्षे नैव आशीर्लिङ्गे परस्मैपदपक्षे उदीच्यात् उदीच्यास्ताम् उदीच्यासुः उदीच्याः उदीच्यास्तम् उदीच्यास्ता उदीच्यासम् उदीच्यास्व उदीच्यास्म आत्मनेपदपक्षे उदीचयिषीष्ठ उदीचयिषीयास्ताम् उदीचयिषीरन् उदीचयिषीष्ठाः उदीचयिषीयास्ताम् उदीचयिषीढ्वम् उदीचयिषीय उदीचयिषीवहि उदीचयिषीमहि। सम्यक्। ततः तत्र लुङि उच्यते अग्रे उदैचिचत् इति मूले पश्यन्तु। उदैचिचत् कथयति लुङि द्विर्वचनेचि इति णिलोपनिषेधात् एवं खलु चिशब्दस्य द्वित्वम् उपसर्गसमानाकारकं पूर्वपदं धातुन्यां प्रयोजके प्रत्यये चिकीर्षति पृथक् क्रियते इत्युक्तेः उदः उपरि आड् इति भावः। एवं च उदः पृथक्करणेन प्रकृत्यैकाचित् प्रकृतिभावान् नटिलोपः इति कथयति। अतः तर्हि उपसर्गसमानाकारकं पूर्वं पृथक् क्रियते इति तु लङि अपि तथैव मन्तव्यं खलु। अतः लङि औदीचयत् इति खलु मया उक्तं। तर्हि तत्र तत्र उत् इति पृथक् कृतश्चेत् उत् अच् उदीचि इति आसीत् खलु उत् ईचि आड्जादिनाम् इति खलु उच्यते। तत्र तादृशी स्थितिः भवति वा इति द्रष्टव्यम्। ईचि इति जायते अतः भवेत् इति चिन्तयामः। तथा चेत् तर्हि तु तत्रापि उदैचयत् इति वक्तव्यं। उदैचयत् उदैचयताम् उदैचयन् इति अवधानेन अत्र द्रष्टव्यम् एकवारं पुनः पश्यामः। लुङि द्विर्वचनेचि इति णिलोपनिषेधात् णिलोपः न भवति क्व उदीचि एवं खलु परतः चिलिचिलेः चङ् इत्यादिकं भवति खलु। चिशब्दस्य द्वित्वम् एवं तर्हि तत्र इ इति पृथक् भवति खलु। का स्थितिः जायते उत् आ इ चिचि अत् पूर्वपदम् उपसर्गसमानाकारं पूर्वपदं धातुन्यां प्रत्यये प्रत्यये चिकीर्षिते पृथक् क्रियते इत्युक्तेः उदः उपरि आड् इति भावः। अस्तु। एवञ्च उदः पृथक्करणेन प्रकृत्यैकाचित् प्रकृतिभावान् नटिलोपः उदः पृथक्करणेन इति भवति प्रकृत्यैकाच् नटिलोपो न भवति इति एवं खलु। परन्तु कस्य टिलोपविषये इदम् उच्यमानमस्ति उदः पृथक्करणेन प्रकृत्यैकाचित् णौ परतः टिलोपः न भवति इति प्रकृतिभावना प्रकृतिभावः भवति इति भावः न टिलोपः टिलोपो न भवति तस्य निमित्तानि लभ्यन्ते इति भावः।
अस्तु, तर्हि रूपाणि उदैचिचत्, उदैचिचताम्, उदैचिचन्, उदैचिचः, उदैचिचितम्, उदैचिचता, उदैचिचम्, उदैचिचाव, उदैचिचाम। आत्मनेपदपक्षे उदैचिचता, उदैचिचेताम्, उदैचिचन्त, उदैचिचथाः, उदैचिचेथाम्, उदैचिचध्वम्, उदैचिचे, उदैचिचावहि, उदैचिचामहि। एवं तर्हि उपसर्गसमानाकारकं पूर्वपदं, परन्तु तत्र अन्यदपि आसीत् खलु, यत्र उपसर्गस्वरूपं सर्वं स्फुटं दृश्यते तत्रैव पृथक्करणम्, अन्यथा न इति पूर्वं विचारितं खलु। अतः लुङि उपसर्गसमानाकारकं पूर्वपदं पृथक्तया श्रूयते वा इति। किमुक्तं तत्र लुङि द्विर्वचनेचि इति णिलोपनिषेधात् चि शब्दस्य द्वित्वम् इति खलु उच्यते। तर्हि प्रकृते अस्तु, चि शब्दस्य द्वित्वं क्रियते चेदपि पूर्वम् उदीचि इति आसीत् खलु, उदीचि ईचि एवं खलु। अतः उपसर्गस्वरूपं तु लङि तत्र लुङि वा लृङि वा स्पष्टतया पृथक्तया श्रूयमाणमेव अस्ति खलु। अतः तत्रापि उपसर्गसमानाकारकं पूर्वपदं पृथक् कर्तव्यमिति अहं चिन्तयामि। अतः लुङि अपि उद आडागमः वृद्धिः ऐ च इष्यत्, उदै च इष्यत्, उदै च इष्यताम्, उदै च इष्यन्, उदै च इष्यः, उदै च इष्यतम्, उदै च इष्यत, उदै च इष्यम्, उदै च इष्याव, उदै च इष्याम इति परस्मैपदपक्षे। आत्मनेपदपक्षे उदै च इष्यत, उदै च इष्येताम्, उदै च इष्यन्त, उदै च इष्यथाः, उदै च इष्येथाम्, उदै च इष्यध्वम्, उदै च इष्ये, उदै च इष्यावहि, उदै च इष्यामहि इति इमानि स्युः इति अहं चिन्तयामि। यदि अत्र मया अन्यथा सिद्धान्तः उक्तः स्यात् तर्हि भवन्तः श्रोतारः तत् परिष्कुर्वन्तु इति प्रार्थये। अग्रे कथयति, प्रतीचयतीति मूले प्रत्यञ्चं प्रतीचयति, नाम प्रत्यञ्चम् आचष्टे प्रतीचयति, तस्य प्रत्यचिचत् तत्रापि तद्वदेव उपसर्गसमानाकारकं पूर्वपदमिति तत्रापि उक्तमस्ति खलु। अस्तु, तर्हि प्रकृते कथं विग्रहः? प्रत्यञ्चं नाम प्रत्यञ्चम् आचष्टे प्रतीचयति खलु, तदेव प्रति इति उपसर्गपूर्वकात् अचधातोः क्विन् प्रत्ययः भवति, तस्य प्रातिपदिकत्वं सम्पाद्यते। प्रति अच्, अन्यतां फलवधायाः इत्यनेन न लोपः भवति, प्रति अच् प्रत्यच् इति जायते। सम्यक्, तत्र प्रातिपदिकात् धात्वर्थे बहुलमिष्टपच्च इत्यनेन णिच् प्रत्यय प्रत्यच् इ इत्यवस्थायाम् अचः इत्यनेन अकारलोपः, तदेव कथितः व्याख्यातः। अचः इत्यल्लोपे चौ इति पूर्वस्य दीर्घः किं जायते तर्हि? प्रतीच इ खलु, प्रति अचः अकारलोपः जातः, प्रति च इ, तदन चौ इत्यनेन दीर्घे सति प्रतीच इ एवं किल। ततः प्रतीचि इति धातुः अत्र सिद्ध्यति। अस्य रूपाणि वदामः। लुङि अत्रापि विशेषः उच्यमानः अस्ति, तत्पश्चात् पश्यामः। आदौ रूपाणि वदामः। लटिपरस्मैपदपक्षे प्रतीचयते, प्रतीचयेते, प्रतीचयन्ते, प्रतीचयसे, प्रतीचयेथे, प्रतीचयद्भे, प्रतीचये, प्रतीचयावहे, प्रतीचयामहे। तथा लिटिपरस्मैपदपक्षे प्रतीचयाञ्चकार, प्रतीचयाञ्चक्रतुः, प्रतीचयाञ्चक्रुः, प्रतीचयाञ्चकर्थ, प्रतीचयाञ्चक्रतुः, प्रतीचयाञ्चक्र, प्रतीचयाञ्चकार, प्रतीचयाञ्चकर, प्रतीचयाञ्चकृव, प्रतीचयाञ्चकृम। ततः असिलिटि नैव, आदौ भुविलिटि प्रतीचयामास, प्रतीचयामास नैव, प्रतीचयां बभूव, प्रतीचयां बभूवतुः, प्रतीचयां बभूवुः, प्रतीचयां बभूविध, प्रतीचयां बभूवथुः, प्रतीचयां बभूव, प्रतीचयां बभूव, प्रतीचयां बभूविव, प्रतीचयां बभूविम। असिलिटि प्रतीचयामास, प्रतीचयामासतुः, प्रतीचयामासुः, प्रतीचयामासिथ, प्रतीचयामासथुः, प्रतीचयामास,
प्रतीचयामास प्रतीचयामासिव प्रतीचयामासिम। ततः आत्मनेपदपक्षे प्रतीचयाञ्चक्रे प्रतीचयाञ्चक्राते प्रतीचयाञ्चक्रिरे प्रतीचयाञ्चक्रिषे प्रतीचयाञ्चक्राते प्रतीचयाञ्चक्रिड्भे प्रतीचयाञ्चक्रे प्रतीचयाञ्चक्रिवहे प्रतीचयाञ्चक्रिमहे। समीचीनं। लुटिपरस्मैपदपक्षे प्रतीचयिता प्रतीचयितारौ प्रतीचयितारः प्रतीचयितासि प्रतीचयितास्थः प्रतीचयितास्थः प्रतीचयितास्मि प्रतीचयितास्वः प्रतीचयितास्मः। आत्मनेपदपक्षे प्रतीचयिता प्रतीचयितारौ प्रतीचयितारः प्रतीचयितासे प्रतीचयितासाथे प्रतीचयिताद्वहे प्रतीचयिताहे प्रतीचयितास्वहे प्रतीचयितास्महे। ततः लृटिपरस्मैपदपक्षे प्रतीचयिष्यति प्रतीचयिष्यतः प्रतीचयिष्यन्ति प्रतीचयिष्यसि प्रतीचयिष्यत्थः प्रतीचयिष्यथ प्रतीचयिष्यामि प्रतीचयिष्यावः प्रतीचयिष्यामः। आत्मनेपदपक्षे प्रतीचयिष्यते प्रतीचयिष्यते प्रतीचयिष्यन्ते प्रतीचयिष्यसे प्रतीचयिष्येथे प्रतीचयिष्यध्वे प्रतीचयिष्ये प्रतीचयिष्यावहे प्रतीचयिष्यामः। तथा लोटिपरस्मैपदपक्षे प्रतीचयतु प्रतीचयतात् प्रतीचयतां प्रतीचयन्तु प्रतीचय प्रतीचयतात् प्रतीचयतं प्रतीचयत प्रतीचयानि प्रतीचयाव प्रतीचयाम। आत्मनेपदपक्षे प्रतीचयतां प्रतीचयेतां प्रतीचयन्तां प्रतीचयस्व प्रतीचयेतां प्रतीचयध्वं प्रतीचयै प्रतीचयावहै प्रतीचयामहि। ततः लङि परस्मैपदपक्षे अत्रापि उपसर्गसमानाकारकं पूर्वपदं पृथक् कर्तव्यम्। अतः अत्र तादृशी अपेक्षा अस्ति वा इति द्रष्टव्यम् अस्ति। अतः प्रत्यचयत् प्रत्यचयतां प्रत्यचयन् प्रत्यचयः प्रत्यचयतं प्रत्यचयत प्रत्यचयं प्रत्यचयाव प्रत्यचयाम। आत्मनेपदपक्षे प्रत्यचयता प्रत्यचयेतां प्रत्यचयन्त प्रत्यचयतः सत्यं तदस्ति एव अत्रापि उपसर्गसमानाकारकं पूर्वपदं पृथक् कर्तव्यं। प्रत्यचयता प्रत्यचयेतां प्रत्यचयन्त प्रत्यचयथाः प्रत्यचयेतां प्रत्यचयध्वं प्रत्यचये प्रत्यचयावहि प्रत्यचयामहि। एवं खलु। ततः विधिलिङ्गि परस्मैपदपक्षे प्रतीचयेत् प्रतीचयेतां प्रतीचयेयुः प्रतीचयेः प्रतीचयेतं प्रतीचयेत प्रतीचयेयं प्रतीचयेव प्रतीचयेम। आत्मनेपदपक्षे प्रतीचयेता प्रतीचयेयातां प्रतीचयेरन् प्रतीचयेथाः प्रतीचयेयाथां प्रतीचयेध्वं प्रतीचयेय प्रतीचयेवहि प्रतीचयेमहि। ततः आशीर्लिङ्गे परस्मैपदपक्षे प्रतीच्यात् प्रतीच्यास्तां प्रतीच्यासुः प्रतीच्याः प्रतीच्यास्तं प्रतीच्यास्त प्रतीच्यासं प्रतीच्यास्व प्रतीच्यास्म। आत्मनेपदपक्षे प्रतीचयिषीष्ट प्रतीचयिषीयास्तां प्रतीचयिषीरन् प्रतीचयिषीष्ठाः प्रतीचयिषीयास्थां प्रतीचयिषीढ्वं प्रतीचयिषीय प्रतीचयिषीवहि प्रतीचयिषीमहि इति इमानि अत्र रूपाणि भवन्ति। लुङि तत्र कथयति प्रत्यचीचत् मूले अस्ति खलु प्रत्यचिचत् कथयति इह अचः इत्यल्लोपे चिशब्दात् प्राग् अटि तकारात् इकारस्य यण् अस्तु। अचः इति अलोपस्य आधीयत्वेपि असमानाश्रयत्वान्न असिद्धत्वं लोपस्य निमित्तत्वात् लोपस्य णिनिमित्तत्वात्। एवं खलु। यतोहि असिद्धवदत्राभावः कुतः क्व तत्र समानाश्रये कर्तव्ये तदसिद्धं स्यात् इति खलु उक्तम्। आटस्तु लुङ् निमित्तत्वात् इति। एवं खलु। अतः तत्र प्रत्यचिचत् प्रत्यचिचतां प्रत्यचिचन् प्रत्यचिचः प्रत्यचिचितं प्रत्यचिचत प्रत्यचिचं प्रत्यचिचाप प्रत्यचिचामिति परस्मैपदपक्षे। आत्मनेपदपक्षे प्रत्यचिचता प्रत्यचिचेतां प्रत्यचिचन्त प्रत्यचिचथाः प्रत्यचिचेतां प्रत्यचिचध्वं प्रत्यचिचे प्रत्यचिचावहि प्रत्यचिचामहि इति च आत्मनेपदपक्षे रूपाणि भवन्ति। अत्र अग्रे कथयति इको सवर्णे इति मूले इको सवर्णे शाकल्यस्य ह्रस्वश्च इति प्रकृतिभावपक्षे प्रति अचिचत् इदं सूत्रं पूर्वं पठितमस्ति खलु। कथयति न समासे इति तु न पृथक्करणेन समासनिवृत्तेः न पृथक्करणे सति
समासनिवृत्तिः भवति। कस्य उपसर्गसमानाकारकस्य पृथक्करणम् इति पक्षे इति भावः। अतः एवं चेत् नाम इको सवर्णे शाकल्यस्य ह्रस्वश्च इति प्रकृतिभावपक्षे प्रति अचिचत् प्रति अचिचतां प्रति अचिचन् प्रति अचिचः प्रति अचिचतं प्रति अचिचता प्रति अचिचं प्रति अचिचाव प्रति अचिचाम आत्मनेपदपक्षे प्रति अचिचता प्रति अचिचेतां प्रति अचिचन्त प्रति अचिचथाः प्रति अचिचेथां प्रति अचिचध्वं प्रति अचिचे प्रति अचिचावहि प्रति अचिचामहि। सम्यक्। लृङि परस्मैपदपक्षे प्रत्यचिष्यत् प्रत्यच नैव प्रत्यचयिष्यत् प्रत्यचयिष्यतां प्रत्यचयिष्यन् प्रत्यचयिष्यः प्रत्यचयिष्यतं प्रत्यचयिष्यता प्रत्यचयिष्यं प्रत्यचयिष्याव प्रत्यचयिष्याम आत्मनेपदपक्षे प्रत्यचयिष्यता प्रत्यचयिष्येतां प्रत्यचयिष्यन्त प्रत्यचयिष्यथाः प्रत्यचयिष्येथां प्रत्यचयिष्यध्वं प्रत्यचयिष्ये प्रत्यचयिष्यावहि प्रत्यचयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे विचारः अस्ति, तं विचारमग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहरदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तु पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते नामधातुप्रकरणस्यास्य 22तमः एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।